सर्वेभ्यो नमो नमः। श्लोक पदान्वय क्रम श्रृंखलायां भवतां सर्वेषां हार्दं स्वागतं करोमि। मित्राणि, श्लोक पद क्रम श्रृंखलायां अद्य वयम् एकं नूतनं श्लोकं पठिष्यामः। सः श्लोकः एवम् अस्ति, भवन्ति नम्रास्तरवः फलोद्गमैः नवाम्बुभिर्दूरविलम्बिनोघनाः अनुद्धताः सत्पुरुषाः समृद्धिभिः स्वभाव एवैष परोपकारिणाम्। स्वभाव एवैष परोपकारिणाम्। पदान्वय क्रमः, तरवः फलोद्गमैः नम्राः भवन्ति, घनाः नवाम्बुभिः दूरविलम्बिनः भवन्ति, सत्पुरुषाः समृद्धिभिः अनुद्धताः भवन्ति। परोपकारिणाम् एष एव स्वभावः भवति। तो अत्र अस्माभिः त्रयाणां पदानाम् अध्याहारः कृतः अस्ति। भवन्ति, पुनः भवन्ति, पुनः अन्ते भवति इति। इदानीम् अर्थं पश्यामः। तरवः वृक्षाः फलोद्गमैः नम्राः भवन्ति। फलोद्गमैः अर्थात् यदा वृक्षाणाम् उपरि फलानि आगच्छन्ति, यदा वृक्षाः फलयुक्ताः भवन्ति, यदा वृक्षाः फलिताः भवन्ति, फलवन्तः भवन्ति, तदा ते कीदृशाः भवन्ति? ते नम्राः भवन्ति। ते नमन्ति, अतीव शोभनः श्लोकः खलु, शिक्षाप्रदः। मनुष्याणां जीवने एका श्रेष्ठा शिक्षा प्रदीयते अनेन श्लोकेन। तदा तरवः फलोद्गमैः नम्राः भवन्ति, अर्थात् यदा वृक्षाः फलिताः भवन्ति तदा ते नमन्ति। अग्रे इतोपि एकम् उदाहरणं प्रदीयते, घनाः नवाम्बुभिः दूरविलम्बिनः भवन्ति। घनाः मेघाः नवाम्बुभिः नूतनजलयुक्ताः मेघाः, यदा मेघेषु घनेषु नूतनं जलम् आगच्छति, जलयुक्ताः भवन्ति, तदा ते दूरविलम्बिनः भवन्ति, ते दूरं प्रसृताः भवन्ति। येषु मेघेषु येषु घनेषु जलं नास्ति ते अल्पाः भवन्ति, परन्तु यदा घनेषु जलम् आगच्छति तदा ते विस्तृतां धारयन्ति, ते प्रसरन्ति दूरात् दूरम्। तथैव यथा तरवः सन्ति
यथा घनाः सन्ति मेघाः सन्ति तथैव सत्पुरुषाः अपि श्रेष्ठपुरुषाः महापुरुषाः महात्मानः समृद्धिभिः अनुद्धता भवन्ति। यदा ये उत्तमाः जनाः सन्ति यदि ते समृद्धाः भवन्ति तेषां पार्श्वे धन ऐश्वर्यादिकम् आगच्छति ते धन ऐश्वर्यादिकम् अर्जयन्ति तदा ते अनुद्धताः भवन्ति ते निरहंकारिणः भवन्ति ते अहंकारशून्याः भवन्ति ते विनम्राः भवन्ति ते विनम्रतां धारयन्ति। अग्रे कथयन्ति परोपकारिणां एष एव स्वभावः भवति। अस्मिन् संसारे ये परोपकारिणः जनाः सन्ति तेषां तु ईदृशः स्वभाव एव वर्तते। ते धनसम्पत्त्यादिकं प्राप्य गर्विताः न भवन्ति ते विनम्राः भवन्ति ते अहङ्कारशून्याः भवन्ति। यथा लोकेपि वयं पश्यामः यथा वृक्षाः सन्ति ते फलवन्तः भवन्ति तदा नम्राः भवन्ति ये मेघाः सन्ति यदा तेषु जलम् आगच्छति तदा ते दूरात् दूरं प्रसृताः भवन्ति। तस्मात् मित्राणि एषः श्लोकः अस्मान् शिक्षयति यत् वयं धन ऐश्वर्यादिकं सम्मानादिकं प्रतिष्ठादिकं यश आदिकं च प्राप्य न कदाचित् अपि गर्विताः स्यामः। वयं सर्वदा विनम्राः स्यामः। एषः श्लोकः एतत् शिक्षयति। मित्राणि अद्य वयं प्रतिज्ञां कुर्मः यत् वयम् ऐश्वर्यशालिनः भवामः चेत् वयं कदाचिदपि गर्विताः न भविष्यामः। वयं सर्वैः सह विनम्रतापूर्वकं व्यवहारं करिष्यामः तदा अस्माकं ऐश्वर्ययशप्रतिष्ठासम्मानादिषु वृद्धिर्भविष्यति। वयम् आदर्शरूपं प्राप्स्यामः। एषा शिक्षा अस्माकं जीवने चरितार्था भवितव्या। अस्तु इदानीम् अस्मिन् श्लोके व्याकरणं पश्यामः। भवन्ति नम्रास्तरवः अत्र सन्धि नम्रास्तरवः तो नम्राः तरवः एवम् आसीत्। इदानीं सन्धिः कृतः कः सन्धिः नम्राः तरवः विसर्जनीयस्य सः विसर्जनीयस्य पुनः सकारादेशः क्रियते पुनः भवति नम्रास्तरवः। फलोद्गमैः फलानाम् उद्गमाः फलोद्गमाः तैः फलोद्गमैः अत्र षष्ठी समासः वर्तते षष्ठीसूत्रेण समासः भवति। पुनः फल उद्गमै इति सन्धिः अपि अस्ति आद्गुणः इति किं भवति गुणः भवति अकार उकारस्य स्थाने
पूर्वपरयो स्थाने गुण आदेशः भवति। फलोद्गमयति तृतीया विभक्ति बहुवचनान्तम्। नवाम्बुभिः नवानि च तानि च अम्बूनि इति नवाम्बूनि तैः नवाम्बुभिः। अत्र कर्मधारय तत्पुरुषः समासः वर्तते। दूरविलम्बिनो भवन्ति, दूरविलम्बिनः एवम् आसीत्, पुनः ओ इति हसि च, अग्रे घ इति आगच्छति, घकारे परतः घकारः हश् प्रत्याहार मध्ये आगच्छति, तस्मात् घकारे परतः पूर्वस्य रुरेफस्य किं भवति, उकारः पुनः आद्गुणः इति गुणः भवति। अनुद्धताः न उद्धताः अनुद्धताः, अत्र नञ् तत्पुरुषमासः। सत्पुरुषाः समृद्धिभिः तृतीया विभक्ति बहुवचनम्। स्वभाव एवैष, तो स्वभावः एव एष एवमस्ति, तर्हि स्वभावः इति विसर्ग, अत्र किं भवति, भो भगो अघो अपूर्वस्य योषि इति सूत्रेण अकारवर्णात् उत्तरस्य रुरेफस्य यकारः भवति, पुनः किं भवति, लोपः शाकल्यस्य इति यकारस्य लोपः भवति, तस्वभाव एव एष, अत्र वृद्धिरेचि इति अवर्णात् उत्तरस्य एचि परतः पूर्वपरयोः स्थाने वृद्धिरेकादेशो भवति। तस्मादत्र वृद्धि इति स्थाने अन्तर्तमः इति कृत्वा ऐ इति भवति एवैष, एवैषः इत्येवम् आसीत्, पुनः एषः सः इत्येतयोः विसर्गस्य सर्वदा लोपः भवति ह्रस्व अकारं विहाय, मया पूर्वमपि बहुशः उक्तम्। एतत्तदोः स्लोपो कोरनै समासे हलि इति सूत्रेण परोपकारिणां, परोपकारिणाम् अत्र षष्ठी विभक्ति बहुवचनान्तम्, परोपकारिणां मनुष्याणाम् एवम् अस्ति। अस्तु, एषः व्याकरणभागः, एषः श्लोकः अस्माभिः अर्थदृष्ट्या व्याकरणदृष्ट्या च पठितः, पूर्णतया अवगतश्च। अस्तु, अत्रैव विरमामः, पुनः नूतनश्लोकं स्वीकृत्य भवतां पुरतः शीघ्रम् आगच्छामि इति। ओम शम।